ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र। जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं। श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम्। आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकम्। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकम्। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकम्। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकम्। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकम्। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं कीलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे। सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थम् समस्तपापक्षयार्थम् श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानवडवानलदेवता राम्बिजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानवडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्त विघ्न दोष निवारणार्थे सर्वशत्रुक्षयार्थे सकल राजकुल सम्मोहनार्थे मम समस्त रोग प्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं च हनुमद्वडवानल स्तोत्र जपमहं करिष्ये। ॐ अस्य श्री हनुमान वडवानल स्तोत्र मन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्त विघ्न दोष निवारणार्थे सर्वशत्रुक्षयार्थे सकल राजकुल सम्मोहनार्थे मम समस्त रोग प्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं च हनुमद्वडवानल स्तोत्र जपमहं करिष्ये। ॐ अस्य श्री हनुमान वडवानल स्तोत्र मन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्त विघ्न दोष निवारणार्थे सर्वशत्रुक्षयार्थे सकल राजकुल सम्मोहनार्थे मम समस्त रोग प्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं च हनुमद्वडवानल स्तोत्र जपमहं करिष्ये। ॐ अस्य श्री हनुमान वडवानल स्तोत्र मन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्त विघ्न दोष निवारणार्थे सर्वशत्रुक्षयार्थे सकल राजकुल सम्मोहनार्थे मम समस्त रोग प्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं च हनुमद्वडवानल स्तोत्र जपमहं करिष्ये। ॐ अस्य श्री हनुमान वडवानल स्तोत्र मन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान वडवानल देवता ह्रां बीजं ह्रीं शक्तिं सौं किलकं। मम समस्त विघ्न दोष निवारणार्थे सर्वशत्रुक्षयार्थे सकल राजकुल सम्मोहनार्थे मम समस्त रोग प्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्त पापक्षयार्थं श्री सीतारामचन्द्र प्रीत्यर्थं च हनुमद्वडवानल स्तोत्र जपमहं करिष्ये। ॐ। अस्य श्रीहनुमानबडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानबडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानबडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानबडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानबडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानबडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानबडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानबडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र जपमहं करिष्ये। ॐ अस्य श्रीहनुमानबडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमानबडवानलदेवता रां बीजं ह्रीं शक्तिं सौं किलकं मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्धयर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद्वडवानलस्तोत्र। जपमहं करिष्ये।